शक्त्यायुक्तो यदि भवति शक्तः प्रभवितुम् न चेदेवं देवो न खलु शरसमन्दितुमपि अतस्त्वामाराध्याम् हरिहरविरिञ्चादिभिरपि प्रणन्तुं स्तोतुं वा कथमकृत पुण्यः प्रभवति तनीयां सम्पांसुम् तव चरणपङ्केरुहभवम् विरिञ्चिः सञ्चिन्वन् विरचयति लोकानविकलम् वहत्येनं शौरिः कथमपि सहस्रेण शिरसाम् हरः संक्षुद्यैनम् भजति वसितो धूलनविधिम् अविद्यानामन्त स्थिरमिहिरद्वीपनगरी जडानां चैतन्य सबकमकरन्दश्रुतिझरी दरिद्राणां चिन्ता मणिगुणनिका जन्मजलदौ निमग्नानां दंष्ट्रा मुररिपुवराहस्य भवति त्वदन्यः पाणिभ्याम् अभयवरदो दैवतगणः त्वमेका नैवासि प्रकटितवराभीत्यभिनया भयादातुं दातुं फलमपि च वाञ्छा समधिकम् शरण्ये लोकानां तव हि चरणावेव निपुणौ हरिस्त्वामाराध्या प्रणतजन सौभाग्यजननी पुराणाली भूत्वा पुररिपुमपि क्षोभमनयत् स्मरोऽपि त्वां नत्वा प्रतिनयनलेह्येन वपुषा मुनीनामप्यन्तः प्रभवति मोहाय महताम् धनुः पौष्पं मौर्वी मधुकरमयी पञ्चविशिखाः वसन्तः सामन्तो मलयमरुदायोधनरतः तदाप्येकः सर्वम् हिमगिरिसुते कामपि कृपाम् अपाङ्गाते लब्ध्वा जगदिदमनङ्गो विजयते वणत्काञ्चीरामा करिकलकुम्भस्तननता परीक्षीणा मध्ये परिणत सरश्चन्द्रवदना धनुर्बाणान् पाशम् चूणिमपि ददाना करतलैः पुरस्तादास्ताम्नः पुरमदितुरावो पुरुषिका सुधा सिन्धोर्मध्ये सुरविटपि वाटी परिवृते मणिद्वीपे नीको पवनवति चिन्तामणिगृहे शिवाकारे मञ्चे परमशिव पर्यङ्क निलयाम् भजन्ति त्वां धन्याः कतिचन चिदानन्दलहरी महीं मूलाधारे कमपि मणिकूले हुतवहम् स्थितं स्वादिष्टाने हृदि मरुतमाकाशमुपरि मनोऽपि भ्रूमध्ये सकलमपि भित्त्वा कुलपदम्